శ్రీమద్ వాల్మీకి రామాయణం సుందరకాండం దిచ సర్గ హనుమత్ ప్రమదవనభంగం దృష్ట్యా రాక్షస సీతం కోయమీ అపృచ్చన్

क्षिनादेन वृक्ष भंगस्वन चबूस्त्र संभ्रांता लंका निवासी विद्रुताछ भयत्रुर्मृगपक्षिण रक्षसा चमित्ता क्रूरा प्रतिपेदी ततो गतायां निद्रायां राक्षस्यो विकृता नद्वनं ददृशुर्भग्नं तं च वीरं महाकपिं सता दृष्ट्वा महाबाहुर्मो महाबलः चकारसु महद्रूपं राक्षसीनां भयावहं ततस्तु गिरिसङ्काशम् अतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा स्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया महा संवादकृत इत्युतः इत्युत आक्षक्ष्वज्ञो विशालाक्षि मा भूते सुभगे भयं संवाद संवादमसिता वाङ्गी त्वया किं कृतवानयम् अता ब्रवीतता साध्वी सीता सर्वांग शोभना रक्षसाम कामरूपाणां विज्ञानेका गतिर्मम यूयेमेवास्य जानितयो यद्वा करिष्यति अहेरे आहिरेव अहेत् पादान विजानाति न संशयः अहमत्यति बीतास्मि नयव जानामि कोह्यहम् वेद्मि राक्षस वैनं कामरूपिणमागतं वैदेह्यवचनं श्रुत्वा राक्षस्यो विद्रुता द्रुतं स्थिता काचिद्गता काश्चित् रावणाय निवेदितुं रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीमं रावणाय न्यवेदिषुः अशोक वनिका मध्ये राजन भीमवतु वपु कपिहि सीतया कृत संवादस इतका वि, इ, मित विक्रमः न च तं जानकी सीता हरिं हरिण लोचन अस्माभिर्बहुधा पृष्ट निवेदयितुमिच्छति वासवस्य भवेद् दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेव तेनैव अद्भुतरूपेण यत्त यत्त तव मनोहरं नाना मृगा मृगगनाकीर्णं प्रभ प्रमदावनम प्रमदावनं अनतत्र कश्चि दृष्ट दुद्रे दुर्देशे यस्तेन न विनाशितः यत्र जानकी देवी सतेन न विनाशितः जानकी रक्षणार्थं श्रमद्वनोपलक्ष्यते अथवा श्रमस्तना धारूप्लवप्राढ़ीता प्रवृद्धि शिमशपा वृक्षा सचतेनारक्षिता स्वयग्रूप्योग योग्र्योग्रूप्योग्रम तम दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन वनं तेन विनाशितम् मनः परिगृहीतां तां तव रक्षो गणेश्वर कीतामभिभाषेत यो नस्यात्यक्तव जीवितः राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः चिताग्निरिवज्ज्वाल कोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्याम् प्रापतन श्रुत बिन्दवः दीताव्यामि न दीपां दीपाव्यां साच्छसि चाचिष स्नेह बिन्दवः आत्मन सदृशान वीरान किंकरानाम राक्षसान् व्यादि देशमहा तेज निग्रहात्तम हनुमते तेषां मशिति सहस्रं किंकरानाम नरस्विनाम् निर्ययूर भवनात् तस्मान् तस्मात् महोदरा महादंष्टा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद् ग्रहणोन्मुखाः ते कपिं तं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महाभाग पतङ्गा इव पावकं ते गताभिर्विचित्राभिः परिगैः काञ्चनाङ्गदैः आजग्मुर् आजग्मुर्वानरश्रेष्ठं शरैरादित्यसन्निभैः मुद्गनैः पट्टिषै शूलैः प्रासतोमरपानय पानयः परिवार्य हनुमन्तं सहसा तस्तु तस्तुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षितावा वा क्षिता वा विद्य विद्यु लाङ्गुलं ननादसमहाध्वनिं स भूत्वा तु महाकायो हनुमान् मारुतात्मजः पुच्छ मारु मा स्फोटयामास लङ्कां शब्देन पूरयन्

जयत यति बलो रामो लक्ष्मणश्च महाबल राजा जयति सुग्रीव राघवेना दासोहम कौसलेन्द्र सेमसकम हनुम शुसैन निहंता मारुतात्मज ना वन सहस्रम मे युद्धे प्रतिबल भव शिला

स्वामि सन्देशनिशङ्कास् ततस्ते राक्षसाः कपिं चित्रै प्रहरणै भीमै अभिपेतुस्ततस्ततः सतै परिवृतशूरैः शूरैः सर्वतः परिगं महाबलः आससा आससादाय सम्भीमं हरिगं सतं परिगमादाय जगान रजनीचरान सपन्नगमिदाकमिवादाय स्फुरंतम विनता सुक् विनतासुतह विचचारामरे वीरह परिगृह्य च वमारुति सुदया मासवज्रेण दैत्यानिवम सहस्रद्र सहत्वा राक्षसान् वीरह किंकरान् मारुतात्मजह युद्धाकांक्षी महावीरस अतोरणम समवस्थितह ततस्तस्मात् भयान् मुक्ताः कतिचित् तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् राक्षसा महाबल निशम्य राज पृतलोचन सामदीदेशम पराक्रम प्रहस्तपुष्पुत्र सुर्जय इत्याशे श्रीमद् रे वाल्मीकिये आदि सुंदरकांडे द्विचत्वारिंशः सर्गः